सत्यवेद सत्यवत जाति वेद व्रत भी तो होगी कोडलेस मान शो मित्र संवर्ण शो भगवत्मा शन इंद्रो बृहस्पति शो विष्णुम नमस्ते वायु त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मां अवतु तद्वक्तारं अवतु अवतु मां अवतु वक्तारं परमश्रद्धेया विद्वद्गोष्ठी वरिष्ठा श्रीमंत डॉक्टर कर्ण सिंह महाभार भारतीय सांस्कृतिक संबंध परिषद महानिदेशक डॉक्टर सुरेश गोयल महाभागा उप महानिदेशिका श्रीमत्या अविनाश जोशी महाभागा सपद्देव पुरस्कार भाज श्रीमंत तत्र नाम रोहण श्रीमंत रोहण पुष्पकुमार सनबिरत्न महाभागा अन्ये च समुपस्थिताः विद्वद्गोष्ठी वरिष्ठाः ज्येष्ठाः प्रेष्ठाः कनिष्ठाश्च अद्य महदिदम् अस्माकं सौभाग्यं यदत्र अस्मासु विराजन्ते संस्कृतानुरागिणः ऑक्सफोर्ड नगरे यस्य संस्कृतं नाम मैक्स मुलर महाभागेन गोतीर्थ इति कृतम् ऋग्वेदसंहितायाः प्रतिसंस्करणे तैरुक्तं गोतीर्थाभिधाननगरे मोक्षमूलभट्टेन प्रतिसंस्कृता ऋग्वेदसंहिता इति ऑक्सफोर्ड इत्यस्य गोतीर्थ ऑक्सफोर्ड गो भवति फोर्ड इति तीर्थ इति भवति गोतीर्थाभिधाननगरे निवसता मोक्षमूलभट्टेन मैक्समूलर इत्यस्यापि तेन नाम संस्कृतरूपतामापादितं तत्र मोक्षमूलभट्टेन प्रतिसंस्कृता ऋग्वेदसंहिता तस्मिन्नेव नगरे तत् कृतानिवासाः श्रीमन्तः इमे पुष्पकुमारमहोदयः पुष्पदेव पुष्पवदेव स्वकीयं सुगन्धं सर्वत्र विकिरन्ति संस्कृतं प्रति येषाम् अनुरागः सर्वथा अनुकरणीयः इदं प्रथमा एतेषाम् अस्मद्देशे यात्रा बहुपरिश्रान्तमेभिः संस्कृतवाङ्मये वाक्यपदीयम् एते सम्प्रति परिशीलयन्ति वाक्यपदीयं नाम अतीव जटिलः ग्रन्थः मया सम्भाषमाणेन एतैः उक्तं यत् अद्यतनैः भाषावैज्ञानिकैः यदुच्यते वाक्यम् अखण्डं तत्त्वमिति सेण्टेन्स् इस् दि इण्डिविजुवल् यूनिट् आफ् स्पीच् इति महतीयं धारणा पाश्चात्यैः अद्यत्वे प्रचारिता सेयं धारणा भरतहरिणा तृतीयशताब्द्यामपि स्वकीयवाक्यपदीय प्रतिपादिता पदेन वर्णा विद्यन्ते वर्णेष्वयवा न च वाक्यान् पदानाम् अत्यन्तं प्रयोगयितुं न कश्चन तत्र पदे वर्णाः न सन्ति पदे वर्णाः न विद्यन्ते यद्यपि श्रुतिपथम् आपतन्ति ते वर्णाः यथा रामः इति कश्चित् यदि आह तर्हि धकारः आकारः मकारः अकारः विसर्जनीयश्च इति वर्णपञ्चकं तत्र श्रुतिपथम् आपतति परन्तु तथापि तत्र वर्णभेदो नास्ति पदे न वर्णाः विद्यन्ते वर्णेषु अवयवापि न सन्ति तत्र कानिचन अक्षराणि सन्ति यानि सन्धि अक्षराणि इति उच्यन्ते
यथा एकारः ओकारः ऐकारः औकारश्च इति एकारः इति अकारः एकारश्च इति उभय संयोगेन निष्पन्नो भवति एवमेव ऐकारः इति आकारस्य एकारस्य च संयोगेन ऐकारो भवति एवमेव तत्र ओकारः इति अकारस्य ओकारस्य संयोगेन ओकारः एवञ्च आकारस्य ओकारस्य संयोगेन औकारः इति वर्णचतुष्टयम् एवञ्च ऋकारेऽपि तत्र प्रतिपादयितुं विस्तरेण तर्हि तत्र एतानि अक्षराणि सन्ति यानि उच्यन्ते सन्ध्यक्षराणि तत्र वर्णेऽपि तत्र भेदो नास्ति अत्र एकारे यद् वर्णद्वयं कल्पितं भवति तत्रापि न कश्चन भेदः एवञ्च वाक्यात् पदानाम् अत्यन्तं प्रयोगो न कश्चन अत्यन्तम् इत्यस्य सर्वथा इत्यर्थः वाक्यात् पदानि पृथक् कर्तुं न शक्यन्ते वाक्यात् पदानाम् अत्यन्तं प्रयोगो न कश्चन अतः वाक्यम् अखण्डतत्त्वमेव स्वीकर्तव्यं भवति इति महाभाष्यकाराणाम् इति वाक्यपदीयकाराणां भवति अथ च मासद्वयपूर्वमेव अहं परमाणु आयोगेन निमन्त्रितः तत्र गतः मया उक्तं तत्र भर्तृहरिणा वाक्यपदीये उक्तम् अणवः सर्वशक्तित्व भेदसंसर्गहेतवः छायातपतमशब्दभावेन परिणामिनः इति तत्र अणवः सर्वशक्तित्वा अणुषु एव सर्वविधा शक्तिर्विद्यते यतः परमाणु ऊर्जया नैकेषां रोगाणां चिकित्सापि कर्तुं शक्यते तत्र कर्करोगादयः केन्सर् इत्यादि ये रोगाः सन्ति तेषां रोगाणामपि चिकित्सा परमाणुशक्तेव कर्तुं शक्यते विद्युद्दीपप्रकाशमपि परमाणुशक्तिः भवति विध्वंसमपि परमाणुशक्तिरेव भवति अतः अणवः सर्वशक्तित्वात् भेदसंसर्गवृत्तयः कदाचित् ते समवयन्ति कदाचित् पृथक् भवन्ति इति भेदसंसर्गवृत्तयः छायातपतमशब्दभावेन परिणामिनः ते अणव एव छायारूपेण आतपरूपेण तमशब्दरूपेण शब्दरूपेण च परिणमन्ति इति भर्ते हरिणा तत्र एकः अतीव उत्कृष्टः सिद्धान्तः प्रतिपादितः तस्मिन् वाक्यपदीये इति परिश्राम्यन्ति इति महत्प्रमोदस्य विषयः तत्र एतेषां साहित्यसाधना सफला भवतु एते कृतकार्याः सन्तु भरतभुवन् समागताः एते अस्मत्परमस्नेहभाजः मधुरां स्मृतिम् इतः नीत्वा स्वदेशं प्रयान्तु सुतरां च सफलाः सन्तु सर्वेषाम् अस्माकम् अपि कामाः इत्येव श्रीभगवच्चरणयोः सम्प्रार्थ्य अत्र भवतां कुशलं मङ्गलं च तम् अनुध्याय अहं स्वकीयां गिरिम् उपसंहरामि योगम् आपके अति आभारी आपके इन अनमोल वचनों के लिए एंड वी कंग्रेचुलेट मिस्टर रोगना वंस अगेन ऑन हिज अचीवमेंट एंड कैरिंग ऑन द लेगेसी ऑफ लर्निंग द सीक्रेट लैंग्वेज एंड टेकिंग इट ऑन अ डिफरेंट लेवल टुगेदर लीज एंड जेंटलमैन आई वुड नाउ लाइक टू इनवाइट मिस अभिलाषा जोशी डायरेक्टर ICCR टू प्लीज कम हियर एंड डिलीवर द वोट ऑफ थैंक्स प्लीज वेलकम मिस अभिलाषा Dear friends, at the end of this program, it is my most pleasurable duty and a privilege to offer a vote of thanks to all of you gathered here today. First of all, I would like to sincerely thank our President ICCR, Dr. Karan Singh, for his very gracious presence and for very kindly giving away the award. I would like to thank him for his very deep and meaningful words, which have given us all a very enriching experience today. I would also like to thank Dr. Suresh Goyal, DG ICCR, for his presence here today with us and for his very kind and inspiring words. I would like to thank Professor Shastri for your very gracious presence here today, sir, and for addressing the gathering. I would like to once again, on behalf of the ICCR, congratulate the Saraswati Sanskrit awardee today, Mr. Rohan Senaviratne. Once again, congratulations to you. And we thank you for being here with us, and I hope that you are having a good trip to India. Last but not the least, my dear friends and colleagues from the Council, thank you so much for being here with us and for making this a wonderful experience for all of us. Thank you.
Professor Vishnam and ladies and gentlemen. With that, of course, we come towards the end of this auspicious ceremony, and we all are indeed very proud to be a part of it this morning here, and blessed also as well. Ladies and gentlemen, with that, I invite you all to join us for some light refreshments in the adjoining multipurpose hall. Thank you to all of us for making this so beautiful and enlightening. Thank you.